आदेशवस्तुविषयसुनसिद्धलक्ष्म्यो यश्चेकनाशयव सन्नवमूर्खिपूरति सर्वोपरि प्रतिफलं वरिवरति कूर्वे कार्येण तस्य मनसा वचसा प्रमा धकारविमलमनसो मनुष्या स्वत्तोझिता नापि परस्परयोऽपि द्रेष्ट्रम् तत्वं विमुक्तय उजाकृतयोगशास्त्रा मा मादेशु एव मम यो ह्यादिनाथवघरागवमत्सजन्मा मत्स्येन्द्रनाथ इति यो गगभोगवृत्ति विश्वापयन्नखिलं सिद्धसुरांश्च जात आदेशयेतुमुमतन्त्रपवित्रमूर्ति यो ह्यदादिनाथ उत भोगभरे विहाय योगम् सत्वमृदयं क्रमतो निनाज नाम््यां नाम् श्रुते स्तुत जयनाथ इति श्रीमतिश्री आदेशयेतु मम तन्त्रपवित्रमूर्ते यश्चानपेकभवभूतगणाकृपात् पात्वातिपीडतहृदय किल कालदण्डात् तस्माद्दुर्लभामपरं सुखं निनाय यद्यद्दण्डनाथ इति सिद्धगणप्रसिद्धा आत्मानमेव ककलेभ्य उपाधिदेशा मयेन नित्यरूपकिलं यशयश्च कस्माद् तस्य प्रवाहकयतो न हि सत्यस्वरूपयितयाः किल सत्यनाथा सत्यस्वरूपकतया सततं हृदङ्गा एकान्ति सततं स्वमुखे पराखे सन्तोषमादधजम् प्रपवस्त यस्मात् सन्तोषनाथयिति गीयत पूर्वाभिधानमपलक्षणमादधानी भूमिमधो मधो भुवनमप्यवीयस्माद यः कूर्म इति शर्मकारिजनानाम् आदेशये तु मम तन्त्रपवित्रमूर्ति पुण्यात्मनां विजयदां किल भुक्तिमुक्ति दाने पुनः परतत्त्वनिषेधनाय परवार्ततानुगुणयोगमयानुभूति यो नोत्तमा जलजालन्धरनाथ नाम सर्वे क्षयेण रहिताभिनाश्चयेन ये चेतना हि गुणरूपविलक्षणत्वाद् गोरक्षनाथ इति यः कथियो यजस्मात् तु मम तन्त्रपवित्रमूर्ति नवनाथनुदेशतदं रुचिरा पठतीयजनपरभादरारतः परितोषपेतसनाथयेतः प्रदती मनोरथतात्मं सुखम् इति श्रीनमनाथस्तुतिसम्पूर्णम्